श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये युद्धकाण्डे 43 सर्गः। युध्यतां तु ततस्तेषां वानराणां महात्मनां रक्षसां सम्बभूवाथ बलकोपः सुदारुणः। ते हयैः काञ्चनापीडैः ध्वजैश्चाग्निशिखोपमैः रथैश्चादित्यसङ्काशैः कवचैश्च मनोरमैः निर्ययुराक्षसव्याघ्राः नादयन्तो दिशो दश राक्षसा भीमकर्माणः रावणस्य जयैषिणः। वानराणामपि चमूः बृहती जयमिच्छताम् अभ्यधावत तां सेनां रक्षसां कामरूपिणाम्। ये तस्मिन्नन्तरे तेषाम् अन्योन्यम् अभिधावतां रक्षसां वानराणां च द्वन्द्वयुद्धम् अवर्तत। अंगदेनेन्द्रजित् सार्धं वालिपुत्रेण राक्षसः अयुध्यत महातेजाः त्र्यम्बकेन यथान्तकः। प्रजङ्घेन च सम्पातिः नित्यं दुर्मर्षणो रणे जम्बुमालिनमारब्धः हनुमानपि वानरः। संगतः सुमहाक्रोधः राक्षसो रावणानुजः समरे तीक्ष्णवेगेन मित्रघ्नेन विभीषणः। तपनेन गजः सार्थं राक्षसेन महाबलः निकुम्भेन महातेजाः नीलोऽपि समयुध्यत। वानरेन्द्रस्तु सुग्रीवः प्रघसेन समागतः संगतः समरे श्रीमान् विरूपाक्षेण लक्ष्मणः। अग्निकेतुश्च दुर्धर्षः रश्मिकेतुश्च राक्षसः सुप्तघ्नो यज्ञकोपश्च रामेण सह संगताः। वज्रमुष्टिस्तु मैन्देन द्विविधेनाशनिप्रभः राक्षसाभ्यां सुघोराभ्यां कपिमुख्यौ समागतौ। वीरः प्रतपनो घोरः राक्षसो रणदुर्धरः समरे तीक्ष्णवेगेन नलेन समयुध्यत। धर्मस्य पुत्रो बलवान् सुषेण इति विश्रुतः स विद्युन्मालिना सार्थम् अयुध्यत महाकपिः। वानराश्चापरे भीमाः राक्षसैरपरैः सह द्वन्द्वं समीयुर्बहुधा युद्धाय बहुभिः सह। तत्रासीत् सुमहद्युद्धं तुमुलं रोमहर्षणं रक्षसां वानराणां च वीराणां जयमिच्छताम्। हरिराक्षसदेहेभ्यः प्रभूताः केशशाद्वलाः
शरीरसङ्घाटवहाः प्रशुश्रुः शोणितापगाः आजघानेन्द्रजित् क्रुद्धः वज्रेणेव शतक्रतुः अंगदं गदया वीरं शत्रुसैन्यविदारणं तस्य काञ्चन चित्रांगं रथं साश्वं ससारथिं जघान समरे श्रीमान् अंगदो वेगवान् कपिः सम्पातिस्तु त्रिभिर्बाणैः प्रजङ्घेन समाहतः निजघानाश्वकर्णेन प्रजङ्घं रणमूर्धनि जम्बुमाली रथस्तस्तु रथशक्त्या महाबलः बिभेद समरे क्रुद्धः हनूमन्तं स्तनान्तरे तस्य तं रथमास्थाय हनूमान् मारुतात्मजः प्रममाथ तलेनाशु सह तेनैव रक्षसा नदन् प्रतपनो घोरः नलं सोऽप्यन्वधावता नलः प्रतपनस्याशु पातयामास चक्षुषी भिन्नगात्रः शरैस्तीक्ष्णैः क्षिप्रहस्तेन रक्षसा ग्रसन्तमिव सैन्यानि प्रघसं वानराधिपः सुग्रीवः सप्तपर्णेन निर्बिभेद जघान च अग्निकेतुश्च दुर्धर्षः रश्मिकेतुश्च राक्षसः सुप्तघ्नो यज्ञकोपश्च रामं निर्बिभिदुः शरैः तेषां चतुर्णां रामस्तु शिरांसि निशितैः शरैः क्रुद्धः चतुर्भिः चिच्छेद घोरैरग्निशिखोपमैः वज्रमुष्टिस्तु मैन्देन मुष्टिना निहतो रणे पपातसरथः साश्वः पुराट्ट इव भूतले निकुम्भस्तु रणे नीलं नीलाञ्जनचयप्रभं निर्बिभेदशरैस्तीक्ष्णैः करैर्मेघमिवांशुमान् पुनः शरशतेनाथ क्षिप्रहस्तो निशाचरः बिभेदसमरे नीलं निकुम्भः प्रजहास च तस्यैव रथचक्रेण नीलो विष्णुरिवाहवे शिरश्चिच्छेदसमरे निकुम्भस्य च सारथेः वज्राशनिसमस्पर्शः द्विविधोऽप्यशनिप्रभं जघानगिरिशृङ्गेण मिषतां सर्वरक्षसाम् द्विविधं वानरेन्द्रं तु नगयोधिनमाहवे शरैरशनिसङ्काशैः स विव्याथाशनिप्रभः सशरैरतिविद्धाङ्गः द्विविधः क्रोधमूर्च्छितः सालेन सरथं साश्वं निजघानाशनिप्रभम् विद्युन्मालीरथस्तस्तु शरैः काञ्चनभूषणैः सुषेणं ताडयामास ननाद च मुहुर्मुहुः तं रथस्थम् अथो दृष्ट्वा सुषेणो वानरोत्तमः गिरिशृङ्गेण महता
रथमाशुन्यपातयत् लाघवेन तु संयुक्तः विद्युन्माली निशाचरः अपक्रम्य रथात् तूर्णं गदापाणिः क्षितौ स्थितः ततः क्रोधसमाविष्टः सुषेणो हरिपुङ्गवः शिलां सुमहतीं गृह्य निशाचरमभिद्रवत् तमापतन्तं गदया विद्युन्माली निशाचरः पक्षस्यभिजगानाशु सुषेणं हरिसत्तमम् गदाप्रहारं तं घोरम् अचिन्त्यप्लवगोत्तमः तां शिलां पातयामास तस्योरसि महामृथे शिलाप्रहाराभिहतः विद्युन्माली निशाचरः निष्पिष्टहृदयो भूमौ गतासुः निपपातः एवं तैर्वानरैः शूरैः शूरास्ते रजनीचराः द्वन्द्वे विमृदितास्तत्र दैत्या इव दिवौकसैः भग्नैः खड्गैर्गदाभिश्च शक्तितोमरपट्टसैः अपविद्धैश्च भिन्नैश्च रथैः साङ्ग्रामिकैर्हयैः निहतैः कुञ्जरैर्मत्तैः तथा वानरराक्षसैः चक्राक्षयुगदण्डैश्च भग्नैर्धरणिसंसृतैः बभूवायोधनं घोरं गोमायुगणसङ्कुलम् कबन्धानि समुत्पेतुः दिक्षु वानररक्षसां विमर्देतुमुले तस्मिन् देवासुररणोपमे विदार्यमाणा हरिपुङ्गवैस्तदा निशाचराः शोणितदिग्धगात्राः पुनः सुयुद्धं तरसा समास्थिताः दिवाकरस्यास्तमयाभिकाङ्क्षिणः इति आर्षे श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये युद्धकाण्डे 43 सर्गः।